श्री साई विभूति मन्त्रम्। महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यासुचे द्वारकामायि भस्मम्। नमस्ते गुरुश्रेष्ठ साईश्वराय। परमं पवित्रं बाबा विभूतिं परमं विचित्रं लीला विभूतिं परमार्थ इष्टार्थ मोक्षप्रदानं बाबा विभूतिं इदमाश्रयामि।